प्राक्पुण्याचलमार्गदर्शित सुधामूर्तिः प्रसन्नः शिवः सोमः सद्गुणसेवितो मृगधरः पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपादोनिधिः प्रागल्भ्येन विजृम्भते सुमनसा वृत्तिस्तदा जायते। धर्मो मे चतुरङ्ग्रिकः सुचरितः पापः विनाशं गतं कामक्रोधमदादयो विगलिता कालाः सुखाविष्कृताः। धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः। धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालाः सुखाविष्कृताः। ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिताम्भोरासि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षां मम सेवकस्य भगवन् विश्वेश भीतिः कुतः।